श्रीभैरवाष्टक। श्रीगणेशाय नमः। श्रीभैरवाय नमः। श्रीभैरवो रुद्रमहेश्वरो यो महाकाल अधीश्वरोऽथ यो जीवनाथोऽत्र विराजमानः श्रीभैरवं तं शरणं प्रपद्ये। पद्मासनासीनमपूर्वरूपं महेन्द्रचरमो परिशोभमानं गदाब्जपाशान्वितचक्रचिह्नं श्रीभैरवं तं शरणं प्रपद्ये। यो रक्तगोरश्च चतुर्भुजश्च पुरः स्थितोद्भासितपानपात्रः भुजङ्गभूयो मितविक्रमो यः श्रीभैरवं तं शरणं प्रपद्ये। रुद्राक्षमाला कलिकाङ्गरूपं त्रिपुण्ड्रयुक्तं शशिबालशुभ्रं जटाधरं श्वानवरं महान्तं श्रीभैरवं तं शरणं प्रपद्ये। यो देवदेवोऽस्ति परः पवित्रः भुक्तिं च मुक्तिं च ददाति नित्यं योऽनन्तरूपः सुखदो जनानां श्रीभैरवं तं शरणं प्रपद्ये। यो बिन्दुनाथो खिलनादनाथः श्रीभैरवी चक्रपनागनाथः महाद्भुतो भूतपतिः परेशः श्रीभैरवं तं शरणं प्रपद्ये। ये योगिनो ध्यानपरानितान्तं स्वान्तःस्थमीशं जगदीश्वरं वै पश्यन्ति पारं भवसागरस्य श्रीभैरवं तं शरणं प्रपद्ये। धर्मध्वजं शङ्कररूपमेकं शरण्यमित्थं भुवनेषु सिद्धं द्विजेन्द्रपूज्यं विमलं त्रिनेत्रं श्रीभैरवं तं शरणं प्रपद्ये। भैरवाष्टकमेतद् यः श्रद्धाभक्तिसमन्वितः सायं प्रातः पठेन्नित्यं स यशस्वी सुखी भवेत्। श्रीभैरवो रुद्रमहेश्वरो यो महाकाल अधीश्वरोऽथ यो जीवनाथोऽत्र विराजमानः श्रीभैरवं तं शरणं प्रपद्ये। पद्मासनासीनमपूर्वरूपं महेन्द्रचरमो परिशोभमानं गदाब्जपाशान्वितचक्रचिह्नं श्रीभैरवं तं शरणं प्रपद्ये। यो रक्तगोरश्च चतुर्भुजश्च पुरः स्थितोद्भासितपानपात्रः भुजङ्गभूयो मितविक्रमो यः श्रीभैरवं तं शरणं प्रपद्ये। रुद्राक्षमाला कलिकाङ्गरूपं त्रिपुण्ड्रयुक्तं शशिबालशुभ्रं जटाधरं श्वानवरं महान्तं श्रीभैरवं तं शरणं प्रपद्ये। यो देवदेवोऽस्ति परः पवित्रः
भुक्तिं च मुक्तिं च ददाति नित्यं योऽनन्तरूपः सुखदो जनानां श्रीभैरवं तं शरणं प्रपद्ये यो बिन्दुनाथो खिलनादनाथः श्रीभैरवी चक्रपनागनाथः महाद्भुतो भूतपतिः परेशः श्रीभैरवं तं शरणं प्रपद्ये ये योगिनो ध्यानपरानितान्तं स्वान्तः स्थमीशं जगदीश्वरं वै पश्यन्ति पारं भवसागरस्य श्रीभैरवं तं शरणं प्रपद्ये धर्मध्वजं शङ्कररूपमेकं शरण्यमित्थं भुवनेषु सिद्धं द्विजेन्द्रपूज्यं विमलं त्रिनेत्रं श्रीभैरवं तं शरणं प्रपद्ये भैरवाष्टकमेतद् यः श्रद्धाभक्तिसमन्वितः सायं प्रातः पठेन्नित्यं स यशस्वी सुखी भवेत्। श्रीभैरवो रुद्रमहेश्वरो यो महाकाल अधीश्वरोऽथ यो जीवनाथोऽत्र विराजमानः श्रीभैरवं तं शरणं प्रपद्ये पद्मासनासीनमपूर्वरूपं महेन्द्रचरमो परिशोभमानं गदाब्जपाशान्वितचक्रचिह्नं श्रीभैरवं तं शरणं प्रपद्ये यो रक्तगोरश्च चतुर्भुजश्च पुरः स्थितोद्भासितपानपात्रः भुजङ्गभूयो मितविक्रमो यः श्रीभैरवं तं शरणं प्रपद्ये रुद्राक्षमाला कलिकाङ्गरूपं त्रिपुण्ड्रयुक्तं शशिबालशुभ्रं जटाधरं श्वानवरं महान्तं श्रीभैरवं तं शरणं प्रपद्ये यो देवदेवोऽस्ति परः पवित्रः भुक्तिं च मुक्तिं च ददाति नित्यं योऽनन्तरूपः सुखदो जनानां श्रीभैरवं तं शरणं प्रपद्ये यो बिन्दुनाथो खिलनादनाथः श्रीभैरवी चक्रपनागनाथः महाद्भुतो भूतपतिः परेशः श्रीभैरवं तं शरणं प्रपद्ये ये योगिनो ध्यानपरानितान्तं स्वान्तः स्थमीशं जगदीश्वरं वै पश्यन्ति पारं भवसागरस्य श्रीभैरवं तं शरणं प्रपद्ये धर्मध्वजं शङ्कररूपमेकं शरण्यमित्थं भुवनेषु सिद्धं द्विजेन्द्रपूज्यं विमलं त्रिनेत्रं श्रीभैरवं तं शरणं प्रपद्ये भैरवाष्टकमेतद् यः श्रद्धाभक्तिसमन्वितः सायं प्रातः पठेन्नित्यं स यशस्वी सुखी भवेत्।
श्रीभैरवो रुद्रमहेश्वरो यो महाकाल अधीश्वरोऽथ यो जीवनाथोऽत्र विराजमानः श्रीभैरवं तं शरणं प्रपद्ये पद्मासनासीनमपूर्वरूपं महेन्द्रचरमो परिशोभमानं गदाब्जपाशान्वितचक्रचिह्नं श्रीभैरवं तं शरणं प्रपद्ये यो रक्तगोरश्च चतुर्भुजश्च पुरः स्थितोद्भासितपानपात्रः भुजङ्गभूयो मितविक्रमो यः श्रीभैरवं तं शरणं प्रपद्ये रुद्राक्षमाला कलिकाङ्गरूपं त्रिपुण्ड्रयुक्तं शशिबालशुभ्रं जटाधरं श्वानवरं महान्तं श्रीभैरवं तं शरणं प्रपद्ये यो देवदेवोऽस्ति परः पवित्रः भुक्तिं च मुक्तिं च ददाति नित्यं यो नान्तरूपः सुखदो जनानां श्रीभैरवं तं शरणं प्रपद्ये यो बिन्दुनाथोऽखिलनादनाथः श्रीभैरवीचक्रपनागनाथः महाद्भुतो भूतपतिः परेशः श्रीभैरवं तं शरणं प्रपद्ये ये योगिनो ध्यानपरानितान्तं स्वान्तः स्थमीशं जगदीश्वरं वै पश्यन्ति पारं भवसागरस्य श्रीभैरवं तं शरणं प्रपद्ये धर्मध्वजं शङ्कररूपमेकं शरण्यमित्थं भुवनेषु सिद्धं द्विजेन्द्रपूज्यं विमलं त्रिनेत्रं श्रीभैरवं तं शरणं प्रपद्ये भैरवाष्टकमेतद् यः श्रद्धाभक्तिसमन्वितः सायं प्रातः पठेन्नित्यं स यशस्वी सुखी भवेत्। श्रीभैरवो रुद्रमहेश्वरो यो महाकाल अधीश्वरोऽथ यो जीवनाथोऽत्र विराजमानः श्रीभैरवं तं शरणं प्रपद्ये पद्मासनासीनमपूर्वरूपं महेन्द्रचरमो परिशोभमानं गदाब्जपाशान्वितचक्रचिह्नं श्रीभैरवं तं शरणं प्रपद्ये यो रक्तगोरश्च चतुर्भुजश्च पुरः स्थितोद्भासितपानपात्रः भुजङ्गभूयो मितविक्रमो यः श्रीभैरवं तं शरणं प्रपद्ये रुद्राक्षमाला कलिकाङ्गरूपं त्रिपुण्ड्रयुक्तं शशिबालशुभ्रं जटाधरं श्वानवरं महान्तं श्रीभैरवं तं शरणं प्रपद्ये यो देवदेवोऽस्ति परः पवित्रः भुक्तिं च मुक्तिं च ददाति नित्यं
यो नान्तरूपः सुखदो जनानां श्रीभैरवं तं शरणं प्रपद्ये यो बिन्दुनाथो खिलनादनाथः श्रीभैरवी चक्रपनागनाथः महाद्भुतो भूतपतिः परेशः श्रीभैरवं तं शरणं प्रपद्ये ये योगिनो ध्यानपरानितान्तं स्वान्तः स्थमीशं जगदीश्वरं वै पश्यन्ति पारं भवसागरस्य श्रीभैरवं तं शरणं प्रपद्ये धर्मध्वजं शङ्कररूपमेकं शरण्यमित्थं भुवनेषु सिद्धं द्विजेन्द्रपूज्यं विमलं त्रिनेत्रं श्रीभैरवं तं शरणं प्रपद्ये भैरवाष्टकमेतद् यः श्रद्धाभक्तिसमन्वितः सायं प्रातः पठेन्नित्यं स यशस्वी सुखी भवेत्। श्रीभैरवो रुद्रमहेश्वरो यो महाकाल अधीश्वरोऽथ यो जीवनाथोऽत्र विराजमानः श्रीभैरवं तं शरणं प्रपद्ये पद्मासनासीनमपूर्वरूपं महेन्द्रचरमो परिशोभमानं गदाब्जपाशान्वितचक्रचिह्नं श्रीभैरवं तं शरणं प्रपद्ये यो रक्तगोरश्च चतुर्भुजश्च पुरः स्थितोद्भासितपानपात्रः भुजङ्गभूयो मितविक्रमो यः श्रीभैरवं तं शरणं प्रपद्ये रुद्राक्षमाला कलिकाङ्गरूपं त्रिपुण्ड्रयुक्तं शशिबालशुभ्रं जटाधरं श्वानवरं महान्तं श्रीभैरवं तं शरणं प्रपद्ये यो देवदेवोऽस्ति परः पवित्रः भुक्तिं च मुक्तिं च ददाति नित्यं यो नान्तरूपः सुखदो जनानां श्रीभैरवं तं शरणं प्रपद्ये यो बिन्दुनाथो खिलनादनाथः श्रीभैरवी चक्रपनागनाथः महाद्भुतो भूतपतिः परेशः श्रीभैरवं तं शरणं प्रपद्ये ये योगिनो ध्यानपरानितान्तं स्वान्तः स्थमीशं जगदीश्वरं वै पश्यन्ति पारं भवसागरस्य श्रीभैरवं तं शरणं प्रपद्ये धर्मध्वजं शङ्कररूपमेकं शरण्यमित्थं भुवनेषु सिद्धं द्विजेन्द्रपूज्यं विमलं त्रिनेत्रं श्रीभैरवं तं शरणं प्रपद्ये भैरवाष्टकमेतद् यः श्रद्धाभक्तिसमन्वितः सायं प्रातः पठेन्नित्यं स यशस्वी सुखी भवेत्। श्रीभैरवो रुद्रमहेश्वरो यो
महाकाल अधीश्वरोऽथ यो जीवनाथोऽत्र विराजमानः श्रीभैरवं तं शरणं प्रपद्ये पद्मासनासीनमपूर्वरूपं महेन्द्रचरमो परिशोभमानं गदाब्जपाशान्वितचक्रचिह्नं श्रीभैरवं तं शरणं प्रपद्ये यो रक्तगोरश्च चतुर्भुजश्च पुरः स्थितोद्भासितपानपात्रः भुजङ्गभूयो मितविक्रमो यः श्रीभैरवं तं शरणं प्रपद्ये रुद्राक्षमाला कलिकाङ्गरूपं त्रिपुण्ड्रयुक्तं शशिबालशुभ्रं जटाधरं श्वानवरं महान्तं श्रीभैरवं तं शरणं प्रपद्ये यो देवदेवोऽस्ति परः पवित्रः भुक्तिं च मुक्तिं च ददाति नित्यं योऽनन्तरूपः सुखदो जनानां श्रीभैरवं तं शरणं प्रपद्ये यो बिन्दुनाथो खिलनादनाथः श्रीभैरवी चक्रपनागनाथः महाद्भुतो भूतपतिः परेशः श्रीभैरवं तं शरणं प्रपद्ये ये योगिनो ध्यानपरानितान्तं स्वान्तः स्थमीशं जगदीश्वरं वै पश्यन्ति पारं भवसागरस्य श्रीभैरवं तं शरणं प्रपद्ये धर्मध्वजं शङ्कररूपमेकं शरण्यमित्थं भुवनेषु सिद्धं द्विजेन्द्रपूज्यं विमलं त्रिनेत्रं श्रीभैरवं तं शरणं प्रपद्ये भैरवाष्टकमेतद् यः श्रद्धाभक्तिसमन्वितः सायं प्रातः पठेन्नित्यं स यशस्वी सुखी भवेत्। श्रीभैरवो रुद्रमहेश्वरो यो महाकाल अधीश्वरोऽथ यो जीवनाथोऽत्र विराजमानः श्रीभैरवं तं शरणं प्रपद्ये पद्मासनासीनमपूर्वरूपं महेन्द्रचरमो परिशोभमानं गदाब्जपाशान्वितचक्रचिह्नं श्रीभैरवं तं शरणं प्रपद्ये यो रक्तगोरश्च चतुर्भुजश्च पुरः स्थितोद्भासितपानपात्रः भुजङ्गभूयो मितविक्रमो यः श्रीभैरवं तं शरणं प्रपद्ये रुद्राक्षमाला कलिकाङ्गरूपं त्रिपुण्ड्रयुक्तं शशिबालशुभ्रं जटाधरं श्वानवरं महान्तं श्रीभैरवं तं शरणं प्रपद्ये यो देवदेवोऽस्ति परः पवित्रः भुक्तिं च मुक्तिं च ददाति नित्यं योऽनन्तरूपः सुखदो जनानां श्रीभैरवं तं
शरणं प्रपद्ये यो बिन्दुनाथो खिलनादनाथः श्रीभैरवी चक्रपनागनाथः महाद्भुतो भूतपतिः परेशः श्रीभैरवं तं शरणं प्रपद्ये ये योगिनो ध्यानपरानितान्तं स्वान्तः स्थमीशं जगदीश्वरं वै पश्यन्ति पारं भवसागरस्य श्रीभैरवं तं शरणं प्रपद्ये धर्मध्वजं शङ्कररूपमेकं शरण्यमित्थं भुवनेषु सिद्धं द्विजेन्द्रपूज्यं विमलं त्रिनेत्रं श्रीभैरवं तं शरणं प्रपद्ये भैरवाष्टकमेतदयः श्रद्धाभक्तिसमन्वितः सायं प्रातः पठेन्नित्यं स यशस्वी सुखी भवेत्। श्रीभैरवो रुद्रमहेश्वरो यो महाकाल अधीश्वरोऽथ यो जीवनाथोऽत्र विराजमानः श्रीभैरवं तं शरणं प्रपद्ये पद्मासनासीनमपूर्वरूपं महेन्द्रचरमो परिशोभमानं गदाब्जपाशान्वितचक्रचिह्नं श्रीभैरवं तं शरणं प्रपद्ये यो रक्तगोरश्च चतुर्भुजश्च पुरः स्थितोद्भासितपानपात्रः भुजङ्गभूयो मितविक्रमो यः श्रीभैरवं तं शरणं प्रपद्ये रुद्राक्षमाला कलिकाङ्गरूपं त्रिपुण्ड्रयुक्तं शशिबालशुभ्रं जटाधरं श्वानवरं महान्तं श्रीभैरवं तं शरणं प्रपद्ये यो देवदेवोऽस्ति परः पवित्रः भुक्तिं च मुक्तिं च ददाति नित्यं योऽनन्तरूपः सुखदो जनानां श्रीभैरवं तं शरणं प्रपद्ये यो बिन्दुनाथो खिलनादनाथः श्रीभैरवी चक्रपनागनाथः महाद्भुतो भूतपतिः परेशः श्रीभैरवं तं शरणं प्रपद्ये ये योगिनो ध्यानपरानितान्तं स्वान्तः स्थमीशं जगदीश्वरं वै पश्यन्ति पारं भवसागरस्य श्रीभैरवं तं शरणं प्रपद्ये धर्मध्वजं शङ्कररूपमेकं शरण्यमित्थं भुवनेषु सिद्धं द्विजेन्द्रपूज्यं विमलं त्रिनेत्रं श्रीभैरवं तं शरणं प्रपद्ये भैरवाष्टकमेतदयः श्रद्धाभक्तिसमन्वितः सायं प्रातः पठेन्नित्यं स यशस्वी सुखी भवेत्। श्रीभैरवो रुद्रमहेश्वरो यो महाकाल अधीश्वरोऽथ यो जीवनाथोऽत्र विराजमानः
श्रीभैरवं तं शरणं प्रपद्ये पद्मासनासीनमपूर्वरूपं महेन्द्रचर्मो परिशोभमानं गदाब्जपाशान्वितचक्रचिह्नं श्रीभैरवं तं शरणं प्रपद्ये यो रक्तगोरश्च चतुर्भुजश्च पुरः स्थितोद्भासितपानपात्रः भुजङ्गभूयो मितविक्रमो यः श्रीभैरवं तं शरणं प्रपद्ये रुद्राक्षमाला कलिकाङ्गरूपं त्रिपुण्ड्रयुक्तं शशिबालशुभ्रं जटाधरं श्वानवरं महान्तं श्रीभैरवं तं शरणं प्रपद्ये यो देवदेवोऽस्ति परः पवित्रः भुक्तिं च मुक्तिं च ददाति नित्यं योऽनन्तरूपः सुखदो जनानां श्रीभैरवं तं शरणं प्रपद्ये यो बिन्दुनाथो खिलनादनाथः श्रीभैरवी चक्रपनागनाथः महाद्भुतो भूतपतिः परेशः श्रीभैरवं तं शरणं प्रपद्ये ये योगिनो ध्यानपरानितान्तं स्वान्तःस्थमीशं जगदीश्वरं वै पश्यन्ति पारं भवसागरस्य श्रीभैरवं तं शरणं प्रपद्ये धर्मध्वजं शङ्कररूपमेकं शरण्यमित्थं भुवनेषु सिद्धं द्विजेन्द्रपूज्यं विमलं त्रिनेत्रं श्रीभैरवं तं शरणं प्रपद्ये भैरवाष्टकमेतद् यः श्रद्धाभक्तिसमन्वितः सायं प्रातः पठेन्नित्यं स यशस्वी सुखी भवेत्। श्रीभैरवो रुद्रमहेश्वरो यो महाकाल अधीश्वरोऽथ यो जीवनाथोऽत्र विराजमानः श्रीभैरवं तं शरणं प्रपद्ये पद्मासनासीनमपूर्वरूपं महेन्द्रचर्मो परिशोभमानं गदाब्जपाशान्वितचक्रचिह्नं श्रीभैरवं तं शरणं प्रपद्ये यो रक्तगोरश्च चतुर्भुजश्च पुरः स्थितोद्भासितपानपात्रः भुजङ्गभूयो मितविक्रमो यः श्रीभैरवं तं शरणं प्रपद्ये रुद्राक्षमाला कलिकाङ्गरूपं त्रिपुण्ड्रयुक्तं शशिबालशुभ्रं जटाधरं श्वानवरं महान्तं श्रीभैरवं तं शरणं प्रपद्ये यो देवदेवोऽस्ति परः पवित्रः भुक्तिं च मुक्तिं च ददाति नित्यं योऽनन्तरूपः सुखदो जनानां श्रीभैरवं तं शरणं प्रपद्ये यो बिन्दुनाथो खिलनादनाथः
श्रीभैरवीचक्रपनागनाथः महाद्भुतो भूतपतिः परेशः श्रीभैरवं तं शरणं प्रपद्ये ये योगिनो ध्यानपरानितान्तं स्वान्तः स्थमीशं जगदीश्वरं वै पश्यन्ति पारं भवसागरस्य श्रीभैरवं तं शरणं प्रपद्ये धर्मध्वजं शङ्कररूपमेकं शरण्यमित्थं भुवनेषु सिद्धं द्विजेन्द्रपूज्यं विमलं त्रिनेत्रं श्रीभैरवं तं शरणं प्रपद्ये भैरवाष्टकमेतद् यः श्रद्धाभक्तिसमन्वितः सायं प्रातः पठेन्नित्यं स यशस्वी सुखी भवेत्।